ब्रह्मणो जगदुपादानत्व विधायकाद् वाक्य जातौ इदम् अनुमानं प्रबलम् इत्यपि शङ्कयेत्। एवं तर्हि न नैककर्तृकत्वाद् अनुमानमपि वेदान्तेभ्यः प्रबलम् आशङ्कितुं शक्यम्। हम्म। कथं विलक्षणैककर्तृकत्वसिद्धौ अपि इति तदभ्युपगमः सत्यम् अभ्युपेत्य वादोऽयम् इत्यपि शब्देनैव ध्वनितम्। तस्मात् सु- शुष्कतार्किकरीतिम् अपहाय परमेश्वरे वेदान्तप्रतिपाद्यया श्रूयतां श्रूयतां ये पक्षः ईश्वर प्रतिविपादानं न भवति तद्कर्तृत्वकुलालवत् इत्यादि अनुमान विरोधात् तो एतावता शुष्कतर्कः वर्तते। जी तदनन्तरं न सिद्धम् ईश्वरम् अनुद्यत ईश्वरः प्रतिविपादानं न भवति ईश्वरस्य श्रुतिसिद्धत्वाभ्युपगमेः धर्मग्राहकमानविरोधात् इदम् अनुमानं नोन्विषेत् सिद्धत्वे तु तत्सिद्धे ईश्वर पक्ष करणेन उन्विषे देव। तो ये उन्वेषः कीदृशः इत्यत्र मीमांस्यते। उपजीव्य जातीयत्वेन शुचिनरकपालम् उपजीव्य जातीयत्वेन तो अस्य उन्मेषः यदि उन्विषे देव यत् प्रोक्तं तत् उन्मेषः कीदृशः शुचिः नरकपालं प्राण्यङ्गत्वात् शङ्खादिवत् एवं विधः ये अनुमानः अत्र सावध्यम् अनुमानं स्यात्। श्रवणम् जी फांज एवं तर्हि अनेककर्तृत्वादि अनुमानमपि वेदान्तेभ्यः प्रबलम् आशङ्कितुं न शक्यम्। अनेककर्तृत्वादि अनुमान अनेककर्तृत्वे तो काचित् श्रुतिः एव नास्ति अस्ति वा? नास्ति सांचण शर्मा महाभाग अनेककर्तृत्वे तु काचित् श्रुतिरेव नास्ति। नास्ति एव आचार्य। सा इति एकवचनं पुरुषोक्ति एकवचनम् एव वर्तते। ततो विराड जायत विराजोऽधिपूरुषः स जातो अत्यरिचत पश्चात् भूमिमथो पुरः तस्मात् जज्ञात् तस्मात् सर्वत्र एकवचन निर्देशः एव वर्तते। वेदान्तेभ्यः प्रबलम् आशङ्कितुं कथं विलक्षण एककर्तृत्वसिद्धौ अपि तदभ्युपगमः सत्यम् अभ्युपेत्य वादोऽयम् इति अपिशब्देनैव ध्वनितम्। ये अपिशब्दः को वर्तते मूले मूले तत्कर्तृकत्वसिद्धौ अपि तो अपि नाम पूर्वपक्षस्य यत् पक्षता धर्मबलादनुमानेन जगतो विलक्षणैककर्तृत्वं यत् साधितं तो तस्य साधने अपि इत्यनेन तस्य तत् कार्त्स्न्येन न सिद्ध्यति। तत् केवलं तत्र शुष्कतार्किकाणां मते अनुमानेन अपि तत् साधितुं शक्यते, किन्तु तत्र निमित्त उपादान कारणं निमित्त उपादान शक्तियुक्त एककर्तृत्वम् अनेन अनुमानेन न सिद्ध्यति। तस्मात् शुष्कतार्किकरीतिम् अपहाय परमेश्वरे वेदांत प्रतिपाद्य यावद्धर्म वैशिष्ट्यम वैशिष्ट्यम उपादित समानेन वेदांत प्रतिपाद्य यावद्धर्म वैशिष्ट्यम उपादित्सा आदातुम इच्छा उपादित्सा तदम द्विवेदी जी आदातुम इच्छा उपादित्सा वैशिष्ट्यम उपादित समानेन तन्निर्वाहाय वेदान्तैः एतत् सिद्धैः सिद्धिः इष्टव्या इति शास्त्र प्रमाणकम् एव ब्रह्म नानुमानक प्रमाणम्। तो अस्माकं भाष्ये यथा गौडपादकारिकायां भगवता भाष्यकारेण प्रोक्तं तत्सर्वं केवलम् आगमेनैव एवं सिद्ध्यति यद्वा तर्केण तर्केण अपि इति लिखितं। तत्रापि अपि इति पदेन यद्यपि तत् निरूपणं न शक्यते, युक्त्या निरूपणं न शक्यते, तथापि ये किं भवति ये केवलं तर्कमात्रम् इच्छन्ति केवलं
उक्ति प्रत्युक्ति मात्रेणैव ब्रह्मतत्त्वं निर्णीयते इति एवं विधा भ्रान्ताः सन्ति। तत्र ब्रह्मणः सद्भावे जगद्कर्तृत्वे सदादिविशिष्टत्वे वा शास्त्राणां प्रामाण्यं नास्ति इति ये न जानन्ति, यद्वा न स्वीकुर्वन्ति, तेषां व्यावर्तनाय अपि इति पदं युक्तम्। इहापि अपिरेव वर्तते। तत्कर्तृकत्वसिद्धौ अपि निमित्तोपादानशक्तियुक्त एककर्तृकत्वसिद्धिः नास्ति। तस्मात् तात्विकगम्यं तत्प्रमाणकं ब्रह्म इति सिद्धम्। च अग्रे एकवारं मूलं पठ्यताम्। जी। अनेन सूत्रेण अनेन सूत्रेण पूर्वाधिकरण प्रतिपादित जगत कारणत्व सिद्ध्युपयोगी सर्वज्ञत्वं ब्रह्मणः शास्त्राणां वेदानां योनित्वात् कारणत्वात् सिद्ध्यति इत्यपि प्रतिपाद्यत इति केचिद् आहुः। सूत्रस्य सूचनात्मकस्यार्थद्वयाभिधाने श्लेषकाव्यवत् वाक्यभेदादिदोषाभावात् पुनरधिकरणान्तरप्रस्तावः। अस्य महतो भूतस्य निःश्वसितम् एतद् दृग्वेदो यजुर्वेदः सामवेद इत्यादिः श्रूयते अस्य विषयः। ब्रह्मणो वेदकर्तृत्वं युक्तं न वा इति सन्देहः न युक्तम् इति पूर्वपक्षः। वाचा विरूप नित्ययेद् इत्यादिर्वाचो नित्यत्व प्रतिपादकायाः श्रुतेः विरोधात् वेदानां ब्रह्मकार्यत्वे पौरुषेयत्वाद् अप्रामाण्य प्रसंगाच्च अस्मात् ब्रह्मणो वेदकर्तृता कथम् इति प्राप्ते ब्रूमः युक्तमेव ब्रह्मणो वेदकर्तृत्वम्। अस्य महतो श्रुतस्य निःश्वसितम् एतद् ऋग्वेदो यजुर्वेदः सामवेद इत्यादि श्रुतेर्निःश्वसितवद् वेदराशेः अप्रयत्नेन ब्रह्मणः प्रादुर्भावावगमात् अष्टादशानामेतेषां विद्यानां भिन्नवर्त्मनाम् आदिकर्ता कविसाक्षात् स्थूल इति श्रुतिः। शूलपाणिः आदिकर्ता कवि साक्षात् शूलपाणिः इति शैव शास्त्रं शैव उपनिषदि एवं वर्तते। शूलपाणिरिति श्रुतिः। अत्र एतावता शूलपाणिरिति श्रुतिः इति परमेश्वरस्य सकलविद्याकर्तृत्वप्रतिपादनात् च। परमेश्वरस्य सकलविद्याकर्तृ एकः ग्रन्थः वर्तते सिद्धान्तबिन्दुः। भवता सिद्धान्तबिन्दु इत्यस्मिन् अस्य मङ्गलाचरणे मधुसूदनस्वामिनः लिखन्ति श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणालसानां बोधाय कुरुवे किमपि प्रयत्नम्। तो तत्र विश्वेश्वरं विश्वगुरुं प्रणम्य, विश्वगुरु इति पदेन श्रीशंकराचार्य नवावतारम् और नवश्चावतारश्च इति येषां विश्वेश्वर विश्वगुरुः इति इत्यस्मिन् श्लेषः वर्तते। विश्वेश्वरः भगवान् विश्वनाथः विश्वगुरुं, तो भङ्ग्यास्य अर्थान्तर ऊहे विश्वगुरुः नाम भवति नास्तिकास्तिक एकादश दर्शनीनां गुरुः। भगवतः विश्वनाथस्य नास्तिकपञ्चदर्शन्याः आस्तिकखडदर्शन्याः गुरुत्वं मन्यते। तत्र नास्तिकपञ्चदर्शन्यां चार्वाक बौद्ध जैन चार्वाक वार्हस्पत्य लौकायतिकाः एतेषां पञ्चानां समाहारः। आस्तिकेषु आस्तिक षड्दर्शनी किं भवति हो मणि त्रिपाठी जी स्वामिना न्याय वैशेषिकी सांख्य योग मीमांसाद्वयम्। तो आहत्य एकादश दर्शनानाम् आचार्यत्वम् आपाततः भगवतः विश्वनाथस्यैव। तथैव प्रोक्तं विश्वगुरुं विश्वेश्वरं विश्वगुरुं प्रणम्य। इहापि सर्वेषां भगवान् शूलपाणिः शिवः आदिकर्ता कविः साक्षात् अष्टादशानाम् एतासां विद्यानां भिन्नवर्तमनः। तो अत्र अष्टादश विद्यास्थानानां कर्तृत्वं भगवतः शूलपाणेः।
अष्टादश विद्यास्थानेषु किं किं भवति वेदाः चत्वारः उपवेदाः और षड्दर्शनानि पुराण इतिहास आदवः एतान् आहत्य अष्टादश स्थानानि भवन्ति। एतेषां कर्तृत्वम् आदिकर्ता कवि साक्षात् शूलपाणिः इति श्रुतिः इति परमेश्वरस्य सकलविद्याकर्तृत्वप्रतिपादनात् अत्र इति श्रुतिः इति अत्र मन्ये अन्यत्रस्मात् उदाहृतं पुराण इतिहास इत्यादिभ्यः पुराणादिभ्यः किमपि अत्र उदाहृतं वर्तते। नो चेत् सर्वान्ते इति श्रुतिः इति वेदे न क्वापि लिख्यते। अच्छा पठ्यताम् अग्रे। इदानीं टीका पठ्यते, व्याख्यानं पठ्यते। वेदानां ब्रह्मका सर्वादौ नित्यस्य प्रतिकायात् श्रुतेः विरोधात् निमित्तोपादानशक्तियुक्तैककर्तृत्वसिद्धिः न भवति केषां मते शुष्कतार्किकानाम् आनुमानिकानां मते। जी तत इति इति पठ्यते। तस्मिन् तन्निर्वाहाय अभ्युपैत्यवादोऽयम् अभिशब्द इत्यनेन ध्वनितं। तस्मात् शुष्कतार्किकरीतिम् अपहाय परमेश्वरे वेदान्त प्रतिपाद्य यावद्धर्मवैशिष्ट्यम् उपादित्समानेन तन्निर्वाहाय वेदान्तैः एतद् सिद्धि इष्टव्या इति शास्त्रप्रमाणकम् एव ब्रह्म नानो न अनुमान नानुमान प्रमाणकम् इति अग्रे भवता पठ्यते। शास्त्र प्रमाणम् एव ब्रह्म न तु अनुमान प्रमाणम्। न अनुमान प्रमाणकम् अन्य अन्येन अन्येन सौम्य सुंगे सुंगेने इत्यादि त्रुटि प्रदर्शितम् अनुमानं तु सदैव सौम्येदमग्र आसीत् इत्यादिना प्रपञ्चेन प्रागुपदिष्टे जगत्कारणे ब्रह्मणि प्रकरणस्य तात्पर्यनिर्णायकम्। यथा कथञ्चित् युक्त्युपन्यासात्मकम् उपपत्तिरूपं लिङ्गं न तु स्वतन्त्रप्रमाणम् इत्यभिप्रेत्य अधिकरणार्थम् उपसंहरति तत् इति। अनेन पूर्वपक्षेणापि परमेश्वरस्य प्रतिपाद्यया वैशिष्ट्यम् अभ्युपगम्यते चेत् पक्षद्वयेपि भेदाभावात् किमर्थम् इदम् अधिकरणम् इत्यपि शङ्का निरस्ता। परमेश्वरस्य आनुमानिकत्वे तदभ्युपगम एव न निर्वहति इति फलभेदसत्त्वेन अधिकरणप्रवृत्तेः इति अत्र सूत्रे भाष्यान्तरप्रदर्शितं वर्णकान्तरम् अपि अङ्गीकृत्य तद् उपपादयितुम् उपक्रमते अनेन इति। किन्तु पठ्यते बहुधा पठ्यते। अत्र सूत्रे भाष्यान्तरप्रदर्शितं वर्णकान्तरमपि अङ्गीकृत्य तद् उपपादयितुम् उपक्रमते अनेन इति। जगत्कारणत्वोपयोगी सार्वज्ञं स्मृतेन जगत्कारणत्वेन
एव आक्षिप्यते साक्षात् च श्रूयते यस्सर्वज्ञस्सर्ववित् इत्यादिषु किमत्र किमत्र हेत्वन्तरगवेषणया अनेन सूत्रेण पूर्वाधिकरण प्रतिपादित जगद कारणत्व सिद्ध्योपयोगी सर्वज्ञत्वं ब्रह्मणः शास्त्राणां वेदानां योनित्वात् कारणत्वात् सिद्ध्यति इत्यपि प्रतिपाद्यत इति केचिदाहो केषाञ्चित् मते अस्य अधिकरणस्य आवश्यकता एव नास्ति। पूर्वतरे किं जन्माद्यस्य इत्यस्मिन् जन्माद्यस्य तेनैव ईश्वरस्य सर्वज्ञत्वं सिद्ध्यत्येव। जी सदी सर्वज्ञत्वे शास्त्रयोनित्वं अपि सिद्ध्यति तस्य अधिकरणस्य का आवश्यकता। तन्निरसनाय तस्य निरसनाय अत्र उच्यते जडकारण सार्वज्ञं श्रुतेन जगत्कारणत्वेन आक्षिप्यते साक्षात् च श्रूयते यः सर्वज्ञः सर्ववित् इत्यादिषु किमत्र हेत्वन्तरगवेषणया हेत्वन्तरगवेषणा अत्र तथापि अथापि तद्गवेषणया जगत्कारण उपयोगिनी सर्वशक्तिकत्वेपि हेत्वन्तरं किम् इति न अन्विष्यते उच्यते। तत्र हेत्वन्तर अन्वेषणम् एकस्य अस्य अधिकरणस्य तत्त्वविबोधयिषया अधिकरण प्रवृत्तेरिति। तो फलभेदेन तत्त्वविबोधिषया सत्त्वेन फलभेदसत्त्वेन तत्त्वविबोधिषया तत्त्वं बोधयितुं विबोधयिषा भवति बोधयितुं यद्वा अवगमयितुम् इच्छा शिष्यादीनां प्रति ज्ञापयितुम् इच्छा भवति बुबोधिषया अधिकरणप्रवृत्तेः तेन किं भवति हेतुन्तरं तत्र अस्य गवेषणं किमर्थं हेतुन्तरम् अन्विष्यते हेतुन्तरं किमर्थं हेतुन्तरं किम् इति न अन्विष्यते उच्यते वेदनित्यत्वं मूलक सर्वजगत्कारणत्वरूपलक्षणा संभव शङ्कानिरासो अपि अनुषङ्गतो लभ्यत इति अन्यतः सिद्ध्यत्यपि सर्वज्ञत्व एव वेदकारणत्वरूपं हेत्वन्तरम् उच्यते। हेतुन्तर किमर्थं हेतुन्तरं भवति यद्यपि तत्सर्वं ज्ञायते जगत्कारणत्वरूपलक्षणाः तत्सर्वं अनुषङ्गतः लभ्यते इत्यतः सिद्ध्यत्यपि सर्वज्ञत्व एव वेदकारणत्वरूपं हेत्वन्तरम् उच्यते। तत्र जगज्जन्मादिहेतुः जन्माद्यस्य यतः इत्यादीनां जगत्कर्तृत्वं सिद्ध्यति किन्तु तेन ईश्वरस्य सर्वज्ञत्वं न सिद्ध्यति। कति सर्वज्ञत्वे जगत्कारणत्वं कथं नो चेत् अस्मदृशानां तत्र नैयायिकानां पक्षे अस्मदादीनाम् अपि जगत्कर्तृत्वं स्यात् किञ्चित् ज्ञानाम् अस्मदादीनाम् अपि जगत्कर्तृत्वं स्यात् कौनम् जी छात्र इदानीम् अग्रे पठ्यताम्। तो अत्र शङ्का निरस्ता उच्यते अत एव वेदनित्यत्वव्यवस्थापनं वियतपादे संगतम् संगतं न अत्र कर्तुं युक्तम् इत्यपि शङ्का निरस्ता अनुषङ्गलब्धे अर्थे पृथक् संगत्यनपेक्षणात् श्लेषकाव्यवत् इति त्रातः काकोदरो येन द्रोग्धापि करुणात्मना पूतना मारणाख्यातः श्रेयस्यस्तु समे विभुः इति श्लिष्टक विपद्ये यथा श्लेषालङ्कारकृत् विच्छत्ति विशेष सिद्धये वक्तुरनेकार्थविवक्षासत्वात् अनेकार्थत्वकृतवाक्यभेदो अनेकार्थप्रतीत्यर्था वाक्यवृत्तिश्च न दोषाय दो तत् केवलं न दोषाय भवति केवलं केवलं वेदव्यतिरिक्ते काव्ये जी सांजी यदि काव्ये एवं विधाः स्यात् तर्हि तो
वेदकर्तुः ईश्वरस्य विप्रलम्भकत्वदोषः आपतेत विप्रलम्भकत्वात् परमेश्वरस्य एव अनाप्तत्वं प्रसज्येत। अस्मिन् ये श्लेषः किं वर्तते? त्रातः का त्रातः काकोदरो येन द्रोगधापि करुणात्मना पूतना मारणाख्यातः श्रेयः सोऽस्तु समीरुः। अस्मिन् श्लिष्टकः कथं भवति? ये काव्यं दिनेश कुमार जी जानाति। अत्र एकः श्लोकः वर्तते, गर्गमावागाः सन्ति किम्? न सन्ति इति प्रतीयते। सन्ति स्वामिचरणाः तत्र। यद्वा नेट् इत्यस्मिन् कश्चित् जी स्वामिचरणः एवं। अनवधानं वर्तते। जी स्वामिचरण। अस्मिन् श्लेषालङ्कारकृति विच्छित्ति विशेषसिद्धये वक्तुः अनेकार्थविवक्षा सत्त्वात् प्रातः काकोदरो येन द्रोगधापि करुणात्मना द्रोगधापि करुणात्मना अत्र श्लेषं विना एव अस्य लगति। श्लेषस्तु भवति चेतो नलङ्कामयि। चेतः अनलं कामये चेतो नलं कामये। अत्र श्लेषाद् न प्रदीयते। श्लेषस्य उदाहरणम् एव न तो बहुधु नाम अत्र एवं इहापि अनेकार्थसूचनसिद्धये सूत्रकृतः तदनुकूल अनेकार्थविवक्षा सत्त्वात् कृतो वाक्यभेदो वाक्यवृत्तिश्च न दोषाय इत्यर्थः। अग्रे पठ्यताम्। अस्य महतो भूतस्य इति वाक्ये जी अस्य महतो भूतस्य इति वाक्ये ब्रह्मणो कर्तृत्वे न सर्वज्ञत्वम् आक्षेप्तुं प्रभवति न वा इति अधिकरणाङ्गसंशयं सिद्धं कृत्वा तदर्थसंशयं दर्शयति ब्रह्मण इति। वेदनित्यत्वपौरुषेयत्वविरोधाविरोधौ संशयबीजम् इत्यभिप्रेत्य तद्विरोधं पूर्वपक्षहेतुं दर्शयति वाचा इति। ननु वर्णानां नित्यत्वेन नित्यया वाचा इति विशेषणम् उपपद्यते। मा एवं यदि वर्णा नित्याः तदा लौकिकवाक्यगता अपि ते नित्या इति विशिष्य वेदवाचि नित्यत्वं विशेषणं न स्यात्। अतो वेदाख्यग्रन्थरूपेण नित्यत्वम् अभिप्रेत्येदं विशेषणं कृतमिति ज्ञायते। ननु विशेषणविशिष्टवर्णरूपस्य वेदस्य नित्यत्वं न सम्भवति आनुपूर्व्याः कृतकत्वादि इति चेत् सत्यं स्वरूपनित्यं न वेदनित्यत्वश्रुतेः अर्थ ईष्यते, किन्तु अविच्छिन्नप्रवाहत्वरूपं प्रवाहनित्यत्वम्। जी न च प्रवाहनित्यत्वे सति स्वरूपानित्यत्वमात्रेण स्वतन्त्रपुरुषप्रणीतत्वरूपं सकर्तृकत्वं सम्भवति। येन ब्राह्मणः सार्वज्ञाक्षेपकं वेदकर्तृत्वं युक्तं स्यात्। तथा सति कालिदासाद्युपज्ञस्य कुमारसम्भवादेरिव वेदस्य प्रवाहः सदा सादिरिव। प्रवाह सादिरेव स्यात्। प्रवाह सादि प्रवाह सादिमत्वात् कुमार यावत् यदानीं कालिदासेन कुमारसम्भवः प्रणीतं रचितं तस्य पूर्वं कुमारसम्भवः महाकाव्यं न आसीत्। एवमेव वेदानामपि प्रवाह सादिरेव स्यात्। तन्नाविष्टं वेदानाम् अस्माभिः तत्र अनादिमत् इति मन्यते। वेदानाम् अनादित्वं मन्यते। तो अत्र श्लेषपाठः अपि वेदविषये न संगच्छति इति तावता स्थापितम्। ननु निःश्वसनश्रुतितो वेदनित्यत्वश्रुतेः किं प्राबल्यकारणम्
येन तद्विरोधात् निश्वसित श्रुति प्रतिपन्नं ब्रह्मणो वेद कर्तृत्वम् अयुक्तम् इति वक्तव्यं स्यात् उच्यते। निश्वसन श्रुतितो निश्वसन श्रुतिः तस्य महतो निश्वसितं यद् ऋग्वेदः यज्जयो यत् साम ये निश्वसनस्यैव नाम निश्वसन श्रुति। निश्वसन श्रुतितो वेदनित्यत्व श्रुतेः किं प्राबल्य कारणम्? वेदनित्यत्व विषये काचित् श्रुतिः वर्तते किम्? अनन्ता वे वैदाः इति कश्चित् ब्राह्मणवाक्यं वर्तते। इदानीं सम्यक् न स्फुरति। अनन्तो वै वेदः यद्वा अनन्तो वै वेदाः, ये वाक्यं किं वर्तते? अनन्ता वै वेदाः। अनन्ता वै वेदाः। तत्र अनन्ता एव यद्यदनन्तं तत्तत् अनादिमत् नवम्। एव अनन्त्यादेव तत्र अनादिमत्वमेव स्वीक्रियताम् आचार्य। यदन्तहीनं तद् आदिहीनम् अपि। अनन्ता वै वेदाः इत्यादि वेदवाक्यवद् निश्वसनश्रुत्या वेदस्य नित्यत्वं न प्रतिपाद्यते इति पूर्वपक्षः। उच्यते निरवकाशत्वं तत्प्राबल्यकारणम्। तत्र नित्यत्वश्रुतेः प्राबल्यकारणं किं? निरवकाशत्वम्। असम्भवत्वनित्यभावानां वेदानां प्रवाहतोऽपि नित्यत्वस्य अनभ्युपगमे तन्नित्यत्वश्रुतेः नास्ति कश्चिद् अवकाशः। निरवकाशत्वम् अवकाशः, तत्र अवकाशः नित्यत्वस्य अनभ्युपगमे तन्नित्यत्वश्रुतेः कश्चिद् अवकाशः नास्ति। प्रवाहतोऽपि नित्यत्वस्य अनभ्युपगमे वेदानां प्रवाहतोऽपि नित्यत्वस्य अनभ्युपगमे तन्नित्यत्वश्रुतेः नास्ति कश्चिद् अवकाशः। वेदकर्तृत्वश्रुतेः अस्ति अवकाशः। अग्रे पठ्यताम्। वेदकर्तृत्वश्रुतेः अवकाशः कथं वर्तते पठ्यताम्। ब्रह्मणैव जी स्वामी। आत्मन इव प्रजापतेः अग्नि आदि इति विच्छिद्य इति पठ्यते। ब्रह्मण इव प्रजापतेः अग्न्यादीनां च वेदकर्तृत्वं श्रूयते। किम् अस्ति स्वामिनः अत्र PDF मध्ये स्पष्टं न भवति। वेदकर्तृत्वश्रुतेः अवकाशः वर्तते। वादिना इदानीं नित्यत्वश्रुतेः तत्र अवकाशः नास्ति। अतः वेदकर्तृत्वम् अयुक्तं। ब्रह्मणो वेदकर्तृत्वम् अयुक्तं। तत्र निश्वसनश्रुतितो वेदनित्यत्वश्रुतिः तत्र वेदस्य नित्यत्वं तेन न सिद्ध्यति। तत्र प्राबल्यकारणम् अस्मात् तद्विरोधात् निश्वसितश्रुतिप्रतिपन्नं ब्रह्मणो वेदकर्तृत्वम् अयुक्तम् इति वक्तव्यं स्यात्। अत्र ब्रह्मणः वेदकर्तृत्वं वेदानां नित्यत्वविषये न वेदकर्तृत्वं ब्रह्मणो वेदकर्तृत्वम् अयुक्तम् इति तु सर्वेभ्यः अकर्तृकत्वात् वेदानां सर्वेभ्यः स्वीक्रियते। किन्तु वेदस्य नित्यत्वे किं प्रमाणं? निरवकाशत्वं तत् प्राबल्यकारणम्। श्रुतिद्वयोः निश्वसनश्रुतेः वेदनित्यत्वश्रुति इत्यनयोः प्राबल्यकारणं किं? कस्य प्राबल्यं? तत्र निरवकाशत्वं प्राबल्यकारणम्। वेदकर्तृत्वश्रुतेः तु अस्ति अवकाशः। अवकाशः कथं? ब्रह्मणैव प्रजापतेरज्ञादीनां च वेदकर्तृत्वं श्रूयते। ब्रह्मणैव प्रजापतेरज्ञादीनां च वेदकर्तृत्वं श्रूयते। अग्नीनामपि वेदकर्तृत्वं भवति किम्? कस्मिंश्चित् शाकीयानां मन्त्रे एवं वरं स्यात्। षड्ढोता भूत्वा प्रजापतिरिदं सर्वमसृजत ऋचो यजो मुंशसामानि एकः। ऋग्वेद एवाग्निरजायत यजुर्वेदो वायो सामवेदादित्यादित्यादिश्रुत्यन्तरेषु। अग्नेः अजायत। अत्र षष्ठी विभक्तिः कस्मिन् पंचमी अर्थे वर्तते। पंचमी विभक्ति ऋग्वेद एव अग्नेरजायत। जी स्वामी पता है। तर्हि अग्निरजायते जनकर्तुः प्रकृति स्वामी पता।
हाँ हाँ यजुर्वेदो वायु सामवेद आदित्यात् वायु तुम्हाला पता नित्य है वो तो अजायति तस्य प्रागासीत् तस्य प्रादुर्भावः अभूत्। आदि सामवेद आदित्यात् इत्यादि श्रुत्यंतरेषु तत्र अग्नि वायुः और सूर्य इत्यादि नाम अपि वेदस्य कर्तृत्वं श्रूयते। न च एकस्मिन् ग्रन्थे बहूनां स्वतन्त्रकर्तृत्वं सम्भवति। ब्रह्मणः वेदकर्तृत्वं शास्त्रयोनित्वम् इति सूत्रेण यत् सूचितं शास्त्रयोनित्वात्, तो तत्र शास्त्राणां शास्त्रम् इति वेद एव। यद्यपि अत्र सर्वाणि अष्टादश विद्यास्थानानाम् उल्लेखः क्रियते श्रीकण्ठाचार्येण, तथापि वेदस्य आदिमत्वात् वेदस्यैव आदिमत्वात् वेद एव वेदस्य एव तत्र प्रामुख्यम्। यतोहि वेद सर्वाणि शास्त्राणि वेदस्य किं भवति वेदानां पूर्ववृत्तत्वे सति एव सर्वेषां शास्त्राणां भवति किं नाम उत्पत्तिः। तर्हि तु वेदेभ्यः समन्वयः क्रियते। ऋग्वेद एव अग्निरजायत यजुर्वेदायत तत् ब्रह्मण एव प्रजापतिरग्न्यादीनां च वेदकर्तृत्वं श्रूयते। षड्भूता भूता प्रजापतिरिदं सर्वमस्सृजत ऋचो यजुंज सामानि ये ततः सामानि जग्जिरे छन्दागुंसि जग्जिरे। ये पुरुष सूक्ते किं वर्तते? जी सांचरणः। पुरुष सूक्ते जी ब्रह्मणः पुरुषस्य सकाशात् उत्पत्तिः कथं वर्तते? तस्मादज्ञात् सर्वभूतरिचः सामानि जग्जिरे सामान्य जगने छंदागुंसि जगने तस्माद्यजायत। तस्मात् यज्ञात् सर्वभूतः। तो अत्र तस्मात् यज्ञात् इति यज्ञात् ऋग्य जो साम वेदत्रयी जायते यद्वा पुरुषात् जायते, अत्र अस्य अर्थः कथम् ऊह्यते? कांताना श्रीचरणे स्फुरणन्ते नारायण त्रय त्रयो वेदा जायन्त अग्निर्ऋग्वेदो वायोर्यजुर्वेदा सामवेदादित्यात् ऐतरेय श्रुतिर्वदति ब्राह्मणम्। वेदा इति अनंता वै वेदाः तैत्तिरीय श्रुतिर्वदति। सा स होवाच ऋग्वेदं भगवोध्येमि यजुर्वेदं सामवेद मत्यथर्वणं मंत्रपरकः। अतश्च त्रय्य पर अपर पर्यायो वेद शब्दो मंत्र भागम एव अभिधत्ते न ब्राह्मण भागम इति तेषाम् अभिसहितम्। एतत् तत्र तैत्तिरीय श्रुति तैत्तिरीय श्रुतिः तैत्तिरीय आरण्यकम् तैत्तिरीय ब्राह्मण ब्राह्मणे लिखितं। केषाञ्चित् मते केचित् सुसाक्षिषु मन्त्रब्राह्मणयोः वेदनामधेयः इति वाक्यं न सत्क्रियते। हाँ तत् मंत्र ब्राह्मण योर वेद नाम ध्येयम आप स्तंभ आपस्तंभीय वचनम स्वयं पादा भगवता कात्यायनः अपि यज्ञ परिशिष्टे लिखितं। कात्यायन यज्ञ प्रतिज्ञा परिशिष्टे मंत्र ब्राह्मण योर वेद नाम ध्येयम आपस्तम्भः कात्यायनश्च। ये तैत्तिरीय उपनिषदि यत् लिखितं, ये तैत्तिरीय आरण्यके यत् लिखितं, तत् तस्मिन् प्रसंगे तस्मिन् प्रसंगे यतोहि कैश्चित् एवं स्वीक्रियते यत् वेदः भवति मंत्रात्मकः और वेदस्य वेद मंत्र रहस्यं भवति ब्राह्मणेषु। आज्ञा तो मंत्र ब्राह्मण
इत्या ब्राह्मणारण्यकम् आहत्य एव मन्त्रार्थः क्रियते। आज्ञा तत्र पारस्कर गृहसूत्रे अस्ति स्वयंपादा विधिर्विधेयस् तर्कश्च वेदः। विधिर्विधेयः तर्कश्च वेदः पारस्करः तत्र व्याख्यात। तो विधि विधि नाम मंत्र विधेयः विषयिता भागः और तत्र वेदः तत्र वेदानाम् अत्र तत्र वेदानाम् अत्र विधेयत्वं तत्र केवलं लक्षणमात्रं क्रियते। आज्ञा विधिर्नाम ब्राह्मणम् एवं विधा वेदाः भवन्ति। विधिर्नाम ब्राह्मणाः विधिर्नाम इष्टकाम चिनोति। अस्यापि वेद एव नाम भवति इति अस्मदादयः। आम तो विधिर्विधेयस् तर्कश्च वेदः। विधिर्विधेय ब्राह्मण तर्कः मीमांसा भागः अनन्यतो उपनिषद भागः। ये अस्य नावेदमिन्मनते तं बृहन्तम् इत्यस्य नारायण भट्टीया टीका अवलोकिता भवता न वा? भाष्यं वा तैत्तिरीय ब्राह्मणे आज्ञा संपन्न भवतां ये प्राप्तं तैत्तिरीय ब्राह्मणम् आद्य एतस्तथा खलु भवतु नाम। अत्र एवं ये विवादाः अत्र एवं विधः प्रसक्ताः कि नित्यत्वस्य अनभ्युपगमः न भवति। नित्यत्वश्रुतिः और ये तत्र प्राबल्यं नित्यत्वश्रुतिः और निश्वसनश्रुतिः इत्यनयोः कस्य प्राबल्यम्? अनभ्युपगमे कन्नित्यत्वश्रुतेः निरवकाशात् तत्र वेदकर्तृत्वश्रुतेः अस्ति अवकाशः। किन्तु वेदानां प्रवाहतोपि नित्यत्वस्य नभ्युपगमे तन्नित्यत्वश्रुतेः अवकाशः नास्ति। केवलं कर्तृत्वश्रुतेः अवकाशः वर्तते। ब्रह्मण एव प्रजापतेरज्ञादीनां वेदकर्तृत्वं श्रूयते। तो ये क्वचित् अस्य येऽपि भवति ये वेदवाक्यानां संगतिः स्वयं तत्र पौर्वापर्यम् अन्विष्य अनुसन्धाय एव किमपि वक्तुं शक्यते। एकेन विदुषा ब्रह्मणः वाग्दैव पश्यन्ति वदति एकाक्षरा वाक् इति मात्रम् उदाहृतं। तत्र सम्पूर्णे अनुवाक्ये एकाक्षरा वाग् द्व्यक्षरा किं भवति, त्र्यक्षरा किं भवति, चतुरक्षरा किं भवति, चतुरक्षरं किं भवति, एवं सम्पूर्णं ताण्ड्यमहाब्राह्मणे एकम् आरभ्य 10 पर्यन्तानां तत्र निरूपणं वर्तते। तो सम्पूर्णं तत्र प्रकरणं परिच्छेदात् इति केवलम् एक पदमात्रम् आदाय पदद्वयं वा आदाय कश्चित् किमपि साधयितुं न शक्नोति। कथं जी? तत्र पौर्वापर्य एकार्थोपनिषद अशेषार्थपर्य यावत् तस्य सम्पूर्णं प्रकरणम् अधीत्य एव एकस्य पङ्क्तेः अर्थः निश्चीयते। उक्तञ्च तन्त्रवार्तिके अच्छा ये अग्रे आगता वयं न चैकस्मिन् ग्रन्थे बहूनां स्वतन्त्रकर्तृत्वं सम्भवति। ये पुरास्य शास्त्रार्थः क्वचित् आसीत्। एक आगमग्रन्थेऽपि कस्यचित् ग्रन्थस्य उदाहरणं दत्तम्। आज्ञा एकस्यैव वेदस्य अत्रैव आसीत् शास्त्रार्थः। एककर्तृत्वे सति मंत्रकर्तारः ऋषयः भवन्ति दृष्टारः वा? किं स्वयंपादा मंत्र ऋषयः मंत्रकर्तारः भवन्ति दृष्टारः वा भवन्ति? मंत्रद्रष्टारः ऋषयो मंत्रद्रष्टारः यास्केन उक्तं ऋषयो मंत्रद्रष्टारः आख्या प्रवचनाच्च आख्या प्रवचनात् च मंत्रदृष्टारः ऋषयः। आम् तत्र नमोऽस्तु एकं ये शान्तिपाठः वर्तते कौशितकी प्राखीयानाम् उपनिषदः कौशितकी ब्राह्मणे आज्ञा नमोऽस्तु देवेभ्यो मंत्रपतिभ्यो मंत्रकृतिभ्यो नमोऽस्तु ऋषिभ्यः। तत्र मंत्रकृतिभ्यः इति पदं प्रयुक्तम्। आज्ञा स्वयंपादा तत्र कृतिभ्यः तत्र उसको व्यवस्थित करने के लिए उनको कृत कर दिया।
वहाँ ब्रह्म पुराण में मैं पढ़ रहा था अभी कल परसों, वहाँ दियों की ये जो भगवान की 24 अवतारों में एक जो ब्राह्मण अवतार है, उन्हों उस ब्राह्मण अवतार में जो कि इनके सहस्त्रार्जुन के गुरु थे, उन्होंने वेदों को व्यवस्थित किया। और हाँ, तो व्यवस्थित करने के उसमें कर्ता ऐसा प्रयोग किया। यद्वा दृश्यम तत्र तत्रापि कर्तृत्वं भवति। दृश्य धातुः अपि कर्म कर्तृवाच्य कर्तरी अपि भवति। दृश्य आज्ञा दृश्य धातुः दृष्टारः तत्र कर्तारः तत्र दृष्टारः इति स्थाने कर्तारः अपि व्याकरण दिशा समीचीनं प्रतीयते। आग्नेषु तंत्र लिखितं नमोस्तु देवीभ्यो मंत्रपतिभ्यो मंत्रकृभ्यो नमोस्तु ऋषिभ्यो मंत्रकृभ्यो नमोस्तु देवीभ्यो मंत्रपतिभ्यः। आज्ञा स्वरसितो सरस्वती नो शन्तमा सुभगामयस्करत सूर्यः ज्योतिषां श्रेष्ठः दीक्षे मामा हिंसी अनेनाधीतेन हो रात्रात् संदधामि रतंवत् वदिष्यामि सत्यं वदिष्यामि। एवं तस्य मंगलाचरणे ऋषयः मंत्रकर्तारः इत्येव भ्रमः जायते। आज्ञा मंत्रकृत्यः तो तया रीत्या तो वेदस्य अपि नैककर्तृत्वम् एव सिद्ध्यति। और यहाँ भी नैककर्तृत्वं सिद्ध्यति। यतो हि वह्ने अग्नेः किं ऋग्वेदः, वायोः यजुर्वेदः और सामवेद आदित्यात्। यहाँ भी नैककर्तृत्वं तो न चैकस्मिन् ग्रन्थे बहूनां स्वतन्त्रकर्तृत्वं सम्भवति। तस्माद् वेदाभिमानी देवतानां प्रजापतेः अग्न्यादिभ्यः जननविषयाणि वेदानामेव तत्प्रवर्तितत्व विषयाणि वा तानि श्रुत्यन्तराणि योजनीयम्। मम तु मते एवं स्फुरति यत् भवता यत् प्रोक्तं व्यवस्थापितम्। आज्ञा यथा मीनावतारे भगवता मीनावतारेण वेदाः उद्धृताः आज्ञा तो तद्वद् उद्धारे एव भवति वेदाः। तत्र अग्रेपि पाखण्डादिभ्यः दूषिताः वेदाः पुनः उद्ध्रियते। आज्ञा तो एवं वेदस्य उद्धारे एव तावत् अत्र अभिप्रेतं, न तु नैककर्तृत्वम्। एककर्तृत्वम् अपि वेदानां नास्ति। वेदानां पर्यायः भवति अकर्तृकाणि। अकर्तृकः वेदः केनापि न कृतं, सर्वेभ्यः श्रुतं तर्हि एव श्रुतिः। तथैव निश्वतिश्रुतेरपि योजनोपपद्यते। यहाँ पे निश्वतिश्रुतेः निश्वसितश्रुतेन तत्र वेदस्य प्रवाहः सादिरेव इति लिखितम्। निश्वसितश्रुतेरपि योजनोपपद्यते। अस्य सर्वम् आगमशास्त्रे अस्य रहस्यं बहु स्पष्टीकृतं, किन्तु तत्सर्वं ध्यानेनैव ध्यानादिभ्यः तत्र ध्यानादिभ्यः दीक्षया शक्तिपातेनैव अस्य अर्थः सम्यक् स्फुरति। पाणिपादात्र श्री दत्तात्रेय अवतार प्रसंगे व्यासः भगवता व्यास वेद व्यासेन लिखितं यत् भूयो भूतात्मनो विष्णोः प्रादुर्भावो महात्मनः दत्तात्रेय इति ख्याता क्षमया परया युतः तेन नष्टेषु वेदेषु प्रक्रियासु मखेषु च चातुर्वर्ण्यं तु संकीर्णे धर्मे शिथिलतां गते अविवर्धति चा धर्मे सत्ये नष्टे नृते स्थिते प्रजासु शीर्यमाणासु धर्मे चाकुलतां गते। तो यहाँ उसको व्यवस्थित किया इन दत्तात्रेय यदि संपूर्णं पठ्यतां धर्मे चाकुलतां गते यज्ञक्रिया वेदा प्रीत्या नीता हितेन वै चातुर्वर्ण्यम संकीर्णं कृतं तेन महात्मनां तेन हैहयराजस्य कार्तवीर्यस्य धीमतः वरदेन वरो दत्तो दत्तात्रेयेण धीमता एतद् बाहुद्वयं यत्ते मृधे मम कृते नघ
शतानि 10 बाहूनां भविष्यन्ति न संशयः पालिष्यसि कृष्णां च वसुधां वसुधाधिप दुर्निरीक्षोरि वृन्दानां धर्मज्ञस्य भविष्यसि एष ते वैष्णवः श्रीमान् प्रादुर्भावोद्भूता शुवा कथितो वै महाराज यथा श्रुत मरिंदम। ये हाँ श्रोतम अरिंदम क्या कहा हुआ आचार्य? ये भगवान वेद व्यास जी यहाँ कह रहे हैं। जी जी अरिंदम यथा है। जी जी। और श्रीमद् भागवत में भी कहा यहाँ दत्तात्रेय जी के अवतार के प्रसंग में अत्रेरपत्यमभिकांक्षत आह तुष्टो दत्तो मयाहमिति यद् भगवान् स दत्तः यत्पाद पंकज पराग पवित्र देहा योगर्धिमा पुरुभईम यदुहैहयाद्याः। श्रीमद् भागवते। तो वेदस्य केवलम एभ्यः व्यवस्था एव कृतम् सर्वत्र कर्तुम् उद्धारः कृतम्। तत्र ब्रह्म वैवर्त पुराणे बृहत कथा वर्तते स्वामीपादा तेन। वहां प्रसंग आया कि वेद व्यास ने इसका वेदों का चतुर्भाग करने से पहले जो है तो भगवान दत्तात्रेय ने इसको चतुर्भाग में व्यवस्थित कर दिया वेदों को। अच्छा अच्छा अच्छा। वेद व्यास जी ने आगे दत्तात्रेयः भगवान कृतयुगस्य अन्ते द्वापरादौ वा प्रादुर्भूतः। ये आइए मनुष्य क्षत्रियों युगस्य कृतयुगस्य अन्ते आज्ञान्ते कृतान्ते अभूत्। हाँ वो सहस्रार वेदव्यास्तस्य पूर्वं यत् एको अग्निर्वर्ण एव च आज्ञा ये कपिल देव से पूर्व हुआ अवतार। प्रणवः वेद एवाग्रे ऋग वेद एवाग्रे एकोऽग्निर्वर्ण एव च इति श्रीमद्भागवते वर्तते। कृतयुगे एक एव वेदः आसीत् एक एव वर्णः वर्णाः अपि तत्र तदानीं पृथक् न आसन्। एक एव वर्णः एको अग्निः एक एव एकर्षि अग्निः आसीत्। एकारपत्य और क्यों आहवनीय और किं कति भवन्ति अग्नयः पञ्चाग्नयः पञ्च एव भवन्ति त्र्यग्नयः आहवनीय गार्हपत्य दक्षिणाग्निः तो एक एव अग्नि एकर्षि नाम अग्नि आसीत् एकोऽग्निर्वर्ण एव च भागवते वर्तते। एक एव वेदः आसीत् स एव वेदः कल्पभेदेन वेदव्यासेन तस्य विभागः कृतं वेदशाखादि विभागः और पुरा यद्दत्तात्रेयेण वेदत्रयी इति विभागः कृतः। आज्ञा कौन का ऋग्यजुर्साम इति विभागः पुरा न आसीत्। आज्ञा एक एव वेदः आसीत् तो कृतान्ते ऋग्यजुर्साम भागः कृतम् और वेदव्यासेन भगवता प्रतिवेदस्य शाखादि विभागः कृतः। आज्ञा कौन एवं व्यवस्थावत् भगवता कपिल अवतारात् प्राक दत्तात्रेय त्रयस्य अवतारः जातः श्रीमद् भागवते इत्थं द्वितीय जी। और तथा परम श्री शंकादि अवतार यज्ञे च कर्दम गृहे द्विजदेवहूत्या स्त्रीभिः समं नवविरात्मगतिं स्वमात्रे ऊचेया समलं गुणसंग पंक मस्मिन् विधूय कपिलस्य गतिं प्रपेदे। 2:3 में बताया स्वामी जी जी कि दत्तात्रेय का अवतार हुआ। इसके बाद ये तावता अस्माकं यत्र प्रकृतं प्रसंगम् अनुसरामः अत्र नैककर्तृकत्वं वेदानां कर्तृत्वविषये वेदानां कर्तृकत्वं नित्यत्वं वा और वेदानां निश्वसितश्रुतिः और नित्यत्वश्रुति इत्यनयोः कस्य प्राबल्यम् इति एतावता मीमांसितम्। न च एकस्मिन् ग्रन्थे बहूनां स्वतन्त्रकर्तृत्वं सम्भवति। एकस्मिन् ग्रन्थे नैकानां स्वतन्त्रकर्तृत्वं न सम्भवति। तस्मात् वेदाभिमानी देवतानां प्रजापतिरग्न्यादिभ्यश्च जनन विषयानि वेदानामेव तत्तत् प्रवर्तितत्वविषयानि वा कानि श्रुत्यन्तराणि इति योजनीयम्।
तथैव निःश्रुतश्रुतेरपि योजनोपपद्यते। तन्तिः पृथिव्यार्यभिमानी देवता वत् तत्तद्दे वेदाभिमानिन्योऽपि देवताः। उक्तं च तन्त्रवार्तिके ग्रहीकत्वादिकरणे शब्दब्रह्मेति यच्चेदं शास्त्रं वेदाख्यमुच्यते तदप्यधिष्ठितं सर्वम् एकेन परमात्मना। तथर्ग्वेदादयो वेदाः प्रोक्ता येऽपि पृथक् पृथक् भोग्यत्वेनात्मनां तेऽपि चैतन्यानुगताः सदा इति अत्र शब्दब्रह्मावच्छिन्नं चैतन्यम् एव वेदः भवति इति मीमांसितम्। ये तन्त्रवार्तिकम् तन्त्रवार्तिकं कस्य मीमांसायाः ग्रन्थः वर्तते। एवम् आचार्य श्लोकवार्तिकं तत्त्ववार्तिकं प्रभट्टपादालः तन्त्रवार्तिकेऽसि ग्रहीकत्वादिकरणे शब्दब्रह्मेति यच्चेदं शास्त्रं वेदाख्यमुच्यते तत्र अनया रीत्या वेदस्य शास्त्रत्वमेव तदप्यधिष्ठितं सर्वम् एकेन परमात्मना। तथर्वेदादयो वेदा प्रोक्ता येऽपि पृथक् पृथक् भोग्यत्वेनात्मनां तेऽपि चैतन्यानुगताः सदा इति तासां च देवतानां ब्रह्मणो जातानामपि समयान्तरे पुनरग्न्यादिभ्यो जननम् उपपद्यते। तो तत्र जातानामपि पुनः यथा भवता प्रोक्तं तत्र केवलं तेषाम् उद्धारकत्वं यद्वा तेषां व्यवस्थापनम् एव तावत् अग्न्यादिभ्यः अभूत् एवमेव अधिकृतं न तु जननम् उपपद्यते। ब्रह्मणो मानसपुत्राणां दक्षनारदवशिष्ठ भृगुवादीनाम् इव समयान्तरे पुनरन्यतोऽपि जननम् अस्य कृते अस्मिन् एव शास्त्रे वर्तते आधिकारिकाधिकरणम् मैत्रावरुणाभ्यां तदस्य द्वितीयं जन्म यथा वसिष्ठः पुरा भगवतः हिरण्यगर्भस्य मानसः पुत्रः ब्रह्मणा मानसः पुत्रः जातः तदनन्तरं पुनः तस्य मित्रावरुणाभ्याम् उत्पत्तिरभूत्। तो तद्भवति तस्य आधिकारिकादिप्रसङ्गे तस्य द्वितीया उत्पत्तिः तत्र कश्चित् विशेषस्य साधिषया पुनः ते उत्पद्यन्ते तत्र एवमेव वेदानाम् अग्न्यादिभ्यः वायोः और आदित्यात् उत्पत्तिः भवति। वस्तुतः वेदस्तु अकर्तृकं वेदस्य पर्याये एव अकर्तकम्। तासां च ब्रह्मणो मानसपुत्राणां यदा एवमादौ ब्रह्मणा प्रवर्तितानाम् अविवेदानां कालक्रमेण लुप्तानां कालान्तरे पुनरज्ञादिभिरपि प्रवर्तितत्वं सम्भवति। ये कस्मिन् पुराणे वर्तते स्कान्दे वर्तते एक एव श्रुतिः तत्र एकशाखा माध्यन्दिनी शाखा अवशिष्यति तस्याः शाखाया एक एव मन्त्रः तत्र कलि चतुर्थचरणे एक एव मन्त्रः अवशिष्यति। ये कस्मिन् पुराणे वर्तते भविष्योत्तरे वा क्वचित् अन्विष्यते कस्मिंश्चित् पुराणे लिखितं ये तत्र एकः तस्य 12 स्कन्धे एकः वर्तते देवी भागवते कदाचित् हिटलर का वहाँ दिया कि इतने साल गंगा रहेंगी, इतने साल ये नदियां रहेंगी, इतने साल ब्राह्मण रहेंगे। सर्वान्ते एका एव माध्यन्दिनी शाखा एव अवशिष्यति। कलौ माध्यन्दिनी शाखा कलौ चंडी विनायकम् तदनन्तरं माध्यन्दिनी शाखाया एक एव मन्त्रः अवशिष्यति। हाँ, वही गायत्री मंत्र ही बचेगा। हाँ, तत्र गायत्री ब्राह्मणं वर्तते सूर्यदारण्यके गायत्री ब्राह्मणं तदनन्तरं पुनः 29तमे कलियुगे 29तमे कृतयुगे पुनः वेदः यथावत् उपस्थास्यति। तो तदानीं वेदानां यः उद्धारः भविष्यति तत् वेदानाम् उत्पत्तिः नास्ति तत् केवलम् उद्धारमात्रम्। यथा भवता प्रोक्तं व्यवस्थापनम् एव तावत् भविष्यति। प्रतिमन्वन्तरं चैषा श्रुतिरन्या विधीयते।
एषा श्रुतिः मन्वन्तरे श्रुतिः परिवर्तते। हाँ, अतो अस्मिन् कल्पे वेदराज और अयं प्रथमं निर्मित इति केन वा सूक्ष्मातिनापि वक्तुं शक्यते प्रतिमन्वन्तरं चैषा श्रुतिरन्या विधीयते। अन्या श्रुतिः विधीयते तर्ह्येव वेदानाम् आनन्त्यम् न चेत् ये केषाञ्चित् ये साम्प्रतिकानां दुराग्रहः वर्तते यावद् वेदराशिः इदानीं प्राप्यते पुस्तकादि आकारेण तावदेव वेदः भवति अनन्ता वै वेदाः इति किमर्थम् उक्तम्? कथं राजन्महाभाग? आज्ञा स्वामिपाद। अनन्ता वै वेदाः इति कथम् उक्तम्? इदानीं यद्वेदानां या काचन एव शाखाः इदानीम् अप्राप्याः। वेदराशिः इदानीं कास्नेन न उपलभ्यते, केवलम् अंशमात्रम् उपलभ्यते और संपूर्णं प्रति वेदे यथा पाठ्यक्रमः परिवर्तते प्रति सत्रे अर्धसत्रे यथा पाठ्यक्रमः परिवर्तते तो तद्विषयः सविषयः तावन्मात्रेण न भवति, तावन्मात्रेण न पर्यवस्यति। वेदैरशून्यैस्त्रिविरेति सूर्यः तत्र तु तो सूर्यमण्डलावच्छिन्नं चैतन्यं भवति शब्द ब्रह्मावच्छिन्नं तत्र मण्डलं मण्डले अर्चिः अर्चिः यः पुरुषः तद्दिनं ये उपाकर्मे अस्माभिः श्रावणी उपाकर्म मंत्रे तत्र अधीतम् आसीत् मण्डलब्राह्मणं। मण्डलब्राह्मणस्य उपरि केनचित् राजहंसानन्द सरस्वती स्वामीचरणेन व्याख्या प्रणीता। अतीव तत्र बहु प्रागल्भ्यं वैदुष्यम् अपि वर्तते। यदि कदाचित् मिलेत् चेत् भवदादिभ्यः नूनमध्ये शतध्वानीय मण्डलब्राह्मणस्य स्वामी राजहंसानंद सरस्वती प्रणीता व्याख्या लिख्यते। यदि क्वचित् अनुष्य प्राप्यते मत्कृते भाग्या प्रति सुरक्षितम्। आज्ञाता स्वामिपादाः अत्र अनन्ता वै वेदाः यत् श्रुतौ तावत् अकारान्तो वेद शब्दो द्विप्रकारः समुपलभ्यते आद्युदात्त अन्तोदात्तश्च तस्य अर्थोऽपि द्विविधः एका शब्दराशिः अपरो दर्भमुष्टिरिति तत्र ग्रन्थराशिवाचकः तत्र ग्रन्थराशिवाचकः सर्वोऽपि आद्युदात्त एव कुसमुष्टिवाचकस्तु अन्तोदात्ता अनयोर्द्वयोर्वेदशब्दयोः आद्युदात्तान्तोदात्तयोः सिद्धिमेव भगवता पाणिनिनापि उच्छादिगणे वृषादिगणे च वेदशब्दद्वयं पठितम् तत्र कुसमुष्टिवाचको रूढः तत्रावयव व्युत्पत्तेः असंभवात् ग्रन्थराशिवाचकस्तु योगरूढः तत्र तत् कुशमुष्टिवाचके कुशमुष्टीनाम् अनन्त्यं तु अनन्त्ये तु कोऽपि अर्थः एव नास्ति। वेदं कृत्वा वेदिं करोति तद्ध्वर्यो कुशमुष्टि इति अस्य आदि किम् आद्युदात्त आद्युदात्त अन्त्योदात्तस्य अत्र प्रसङ्गः नास्ति। आनन्त्यं शब्दराशेरेव अनन्त्यं तत्र ऋग्वेदे वर्तते क्वचिदस्याः परमं जगाम। तत्र अर्थात् स्वामिपाद अलौकिकम् अर्थं यो वेदेत् स वेदा तो अनन्ता वै वेदा। अत्र एवं भवति एवं प्रयोगः भवति अनन्त्यम् अनन्ता वै वेदाः यद्यद् अनन्तः तत्तत् अनादिः अज्ञान यथा वेदः अनन्त्यं तत्र अन्तवर्ज्यम् अनन्त्यं तत्र अन्तस्य निषेधः वर्तते नय समासेन अज्ञान तद्वद् अनादित्वम् अपि भवति। ये समीचीनं शर्माजी यद्यदनादि तत्तत् अनन्तम् तत् सम्यक् आचार्य किन्तु परिच्छिन्न भेद एव प्राप्यते कुतो आनन्ति इति प्रश्नस्य उत्तरं वेदार्थस्य ब्रह्मणा आनन्त्यात् तत्पादकस्य शब्दराशेरपि आनन्त्यं स्वीकार्यमेव
तत्र पदार्थयोः शब्दार्थयोः तादात्म्यः। नहीं, किन्तु अत्र नित्यत्वं यदि अस्माभिः साध्यते तर्हि अनन्त्यं यदि यतो हि वेदा अनन्ताः अतैव अनादिमन्तः एवम् अतएव नित्यः। अतैव तस्मिन् प्रकरणे तत्र विष्णुपुराणेऽपि अस्ति स्वामिपादात् सर्वेषां तु सनामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्येवादौ देवादीनां चकार सा विष्णुपुरम्। ये वेद शब्देभ्यः ब्रह्मसूत्रे वर्तते। शब्द इति चेत् न अतः प्रभवात् प्रत्यक्षानुमानाभ्यां ब्रह्मसूत्रम् अस्मिन्नेव वर्तते ब्रह्मसूत्रे। तो तत्र शब्द इति चेत् न अतः प्रभवात् शब्देनैव इन्द्रादिपदानाम् इन्द्रादिपदेषु सत्सु एव इन्द्रादिदेवतानाम् उत्पत्तिर्भवति। नहीं इन्द्रादिषु उत्पन्नेषु सत्सु तेषाम् इन्द्र इत्यादि अविधानानि क्रियन्ते। अच्छा, अद्य तावता विरमिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभात। जय नारायण। चरणे प्रणन्ते कांतादा। वेदानधीत्य वेदौ वा वेदं वाप्यथा क्रमम्।